सदा तद्रजा पुंजवर्णा करयुगलधतेष्टा भीतिगमाम्बुजा च मणिमय मुकुलाढ्या अलङ्कृता कल्पजालैर्भवतु भुवनमाता सन्ततं श्रीः श्रीयिनाः ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामं हिरण्यं बिन्देयं गामस्त्वं पुरुषान्नहम् अस्य पूर्वां रथमत्यां हस्तनादप्रबोधिनीं श्रियं देवी मुहुरे श्रीमां देवी युगतां कां सुस्मितां हिरण्यप्राकारामाद्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सतां पद्मवर्णां ताभिहोपवे श्रियं चन्द्रां प्रभासां यस्या ज्वलन्तीं श्रियं लोके देवदुष्टामुदारणां तां पद्मनेमि शरणं प्रबध्ये अलक्ष्मीर्मेन सतां तां वर्णे आदित्यवर्णे तपसोऽधिजातौ वनस्पतिस्थो वृक्षोऽथ बिल्वाः तस्य फलानि तपसानुसन्तो मायान्त्राय सवाह लक्ष्मीः उपैतमां देवसखाः कीर्तिस्मणिनाथः प्रादुर्भूतोऽस्मै स्वराष्ट्रेऽस्मिन् कीर्तिमृद्ध्यं ददातु मे स्थितपासामलां ज्येष्ठां लक्ष्मीमलासयाम्यहम् अभूतिं समृद्ध्यं च सर्वानुनयत मे गृहात् गन्धद्वारां दुराधरसां निपृष्टां करेष्णें ईश्वरीं सर्वभूतानां कामयोपवीये श्रियं मनसा कामभाकोति भासा सत्यमसेमहि वधूनां रूपमन्यस्य मयि श्रीश्रितां यसाः कर्दमेन प्रजाभूतो मयि सम्भवा कर्दमा श्रियं वासय मे कुले मातरं पद्ममालने आपासृजन्ति सिनिधाने चिकलितवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्पकर्णीं पुष्टिं पिङ्गलां पदमार्णीं चन्द्राभरणमयीं लक्ष्मीं जातवेदम् आवह आद्रां यः कर्णीं यष्टि सुवर्णां हेमवार्णीं सूर्याभरणमयीं लक्ष्मीं जातवेदम् आवह तावा आवह जातवेदो लक्ष्मीर्पगामिनीं यस्याभरण्यं प्रभूतिं गावो दास्वस्वान् बिन्देयं पुरुषानहं या शुचिः प्रियतो भूत्वा जुहिदाद्यमनवहं सूक्तं पञ्चदशसमजा श्रीकामः सततं जपेतो लक्ष्मीर्पणमस्तु।